श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि कूटमुद्गरपाणींश्च दण्डायुधधरानपि दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा धन्विनः खड्गिनश्चैव शतघ्नी मुसलायुधान् धन्विनः खड्गिनश्चैव शतघ्नी मुसलायुधान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् धन्विनः खड्गिनश्चैव शतघ्नी मुसलायुधान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् नातिस्थूलान् नातिकृशान् नातिदीर्घातिह्रस्वकान् नातिस्थूलान् नातिकृशान् नातिदीर्घातिह्रस्वकान् नातिगौरान् नातिकृष्णान् नातिकुब्जान् न वामनान् नातिगौरान् नातिकृष्णान् नातिकुब्जान् न वामनान् नातिस्थूलान् नातिकृशान् नातिदीर्घातिह्रस्वकान् नातिगौरान् नातिकृष्णान् नातिकुब्जान् न वामनान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः पताकाध्वनिजश्चैव ददर्श विविधायुधान् पताकाध्वजिनश्चैव ददर्श विविधायुधान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः पताकाध्वजिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव पट्टिशाशनिधारिणः पट्टिशाशनिधारिणः। शक्तिवृक्षायुधांश्चैव शक्तिवृक्षायुधांश्चैव पट्टिशाशनिधारिणः पट्टिशाशनिधारिणः। क्षेपणीपाशहस्तांश्च क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः ददर्श स महाकपिः। क्षेपणीपाशहस्तांश्च क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः ददर्श स महाकपिः। शक्तिवृक्षायुधांश्चैव पट्टिशाशनिधारिणः क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः। स्रग्विणस्त्वनुलिप्तांश्च स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् वराभरणभूषितान्। स्रग्विणस्त्वनुलिप्तांश्च स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् वराभरणभूषितान्। नानावेषसमायुक्तान् नानावेषसमायुक्तान्। यथा स्वैरगतान् बहून् यथा स्वैरगतान् बहून्। नानावेषसमायुक्तान् नानावेषसमायुक्तान्। यथा स्वैरगतान् बहून् यथा स्वैरगतान् बहून्। स्रग्विणस्तनुलिप्तांश्च वराभरणभूषितान् नानावेषसमायुक्तान् यथा स्वैरगतान् बहून्। तीक्ष्णशूलधरांश्चैव तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् वज्रिणश्च महाबलान्। तीक्ष्णशूलधरांश्चैव तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् वज्रिणश्च महाबलान्। शतसाहस्रमव्यग्रम् शतसाहस्रमव्यग्रम् आरक्षं मध्यमं कपिः आरक्षं मध्यमं कपिः। शतसाहस्रमव्यग्रम् शतसाहस्रमव्यग्रम् आरक्षं मध्यमं कपिः आरक्षं मध्यमं कपिः। तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रम् आरक्षं मध्यमं कपिः। रक्षोधिपतिनिर्दिष्टम् रक्षोधिपतिनिर्दिष्टम् ददर्शान्तपुराग्रतः ददर्शान्तपुराग्रतः। रक्षोधिपतिनिर्दिष्टम् रक्षोधिपतिनिर्दिष्टम् ददर्शान्तपुराग्रतः ददर्शान्तपुराग्रतः। स तदा तद्गृहं दृष्ट्वा स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणम् महाहाटकतोरणम्। स तदा तद्गृहं दृष्ट्वा स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणम् महाहाटकतोरणम्। रक्षोधिपतिनिर्दिष्टम् ददर्शान्तपुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणम्। राक्षसेन्द्रस्य विख्यातम् राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ध्नि प्रतिष्ठितम् अद्रिमूर्ध्नि प्रतिष्ठितम्। राक्षसेन्द्रस्य विख्यातम् राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ध्नि प्रतिष्ठितम् अद्रिमूर्ध्नि प्रतिष्ठितम्। पुण्डरीकावतंसाभिः पुण्डरीकावतंसाभिः परिकाभिः समावृतम् परिकाभिः समावृतम्। पुण्डरीकावतंसाभिः पुण्डरीकावतंसाभिः परिकाभिः समावृतम् परिकाभिः समावृतम्। राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ध्नि प्रतिष्ठितम् पुण्डरीकावतंसाभिः परिकाभिः समावृतम्। प्राकारावृतमत्यन्तम् प्राकारावृतमत्यन्तम् ददर्श स महाकपिः ददर्श स महाकपिः। प्राकारावृतमत्यन्तम् प्राकारावृतमत्यन्तम् ददर्श स महाकपिः ददर्श स महाकपिः। त्रिविष्टपनिभं दिव्यम् त्रिविष्टपनिभं दिव्यम् दिव्यनादविनादितम् दिव्यनादविनादितम्। त्रिविष्टपनिभं दिव्यम् त्रिविष्टपनिभं दिव्यम् दिव्यनादविनादितम् दिव्यनादविनादितम्। प्राकारावृतमत्यन्तम्। ददर्श स महाकपिः। त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितम्। वाजिहेषितसङ्घुष्टं वाजिहेषितसङ्घुष्टं नादितं भूषणैस्तथा नादितं भूषणैस्तथा। वाजिहेषितसङ्घुष्टं वाजिहेषितसङ्घुष्टं नादितं भूषणैस्तथा नादितं भूषणैस्तथा। रथैर्यानैर्विमानैश्च रथैर्यानैर्विमानैश्च तथा गजहयैः शुभैः तथा गजहयैः शुभैः। रथैर्यानैर्विमानैश्च रथैर्यानैर्विमानैश्च तथा गजहयैः शुभैः तथा गजहयैः शुभैः। वाजिहेषितसङ्घुष्टं नादितं भूषणैस्तथा रथैर्यानैर्विमानैश्च तथा गजहयैः शुभैः। वारणैश्च चतुर्दन्तैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः श्वेताभ्रनिचयोपमैः। वारणैश्च चतुर्दन्तैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः श्वेताभ्रनिचयोपमैः। भूषितं रुचिरद्वारं भूषितं रुचिरद्वारं मत्तैश्च मृगपक्षिभिः मत्तैश्च मृगपक्षिभिः। भूषितं रुचिरद्वारं भूषितं रुचिरद्वारं मत्तैश्च मृगपक्षिभिः मत्तैश्च मृगपक्षिभिः। वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः भूषितं रुचिरद्वारं मत्तैश्च मृगपक्षिभिः। रक्षितं सुमहावीर्यैः रक्षितं सुमहावीर्यैः यातुधानैः सहस्रशः यातुधानैः सहस्रशः। रक्षितं सुमहावीर्यैः रक्षितं सुमहावीर्यैः यातुधानैः सहस्रशः यातुधानैः सहस्रशः। राक्षसाधिपतैर्गुप्तं राक्षसाधिपतैर्गुप्तं आविवेश गृहं कपिः आविवेश गृहं कपिः। राक्षसाधिपतैर्गुप्तं राक्षसाधिपतैर्गुप्तं आविवेश गृहं कपिः आविवेश गृहं कपिः। रक्षितं सुमहावीरैः यातुधानैः सहस्रशः राक्षसाधिपतैर्गुप्तम् आविवेश गृहं कपिः। सहेमजाम्बूनदचक्रवालं सहेमजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितान्तं महार्हमुक्तामणिभूषितान्तं। सहेमजाम्बूनदचक्रवालं सहेमजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितान्तं महार्हमुक्तामणिभूषितान्तं। पराध्यकालागरुचन्दनाक्तं पराध्यकालागरुचन्दनाक्तं सरावणान्तःपुरमाविवेश सरावणान्तःपुरमाविवेश। पराध्यकालागरुचन्दनाक्तं पराध्यकालागरुचन्दनाक्तं सरावणान्तःपुरमाविवेश सरावणान्तःपुरमाविवेश। सहेमजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितान्तं पराध्यकालागरुचन्दनाक्तं सरावणान्तःपुरमाविवेश। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे लङ्कापुरी प्रवेशो नाम चतुर्थः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम।